अमावास्या इति नाम किमर्थं जातं कस्याश्चित् तिथेः तत्र कारणं वर्तते अमा इति अव्ययम् अमा इति अव्ययस्य सः टुगेदर् इत्यर्थः तस्यां तिथौ सूर्याचन्द्रमसौ सः भवतः अमा सः वसतः सूर्याचन्द्रमसौ अस्यामिति अमावास्या अमावास्या अमावस्या इति रूपद्वयमपि वर्तते अत एव अमात्यः इति मन्त्रिणः नाम राज्ञा सह वर्तते इति अत एव अमात्यः इति शब्दः अपि जातः तर्हि कुः विषये अमरे अस्ति तत्र सा दृष्टेन्दुस्सिनीवाली सा नष्टेन्दुकला कुहूः इत्यवरः राका इत्यस्य पूर्णे राका निशाकरे निशाकरे पूर्णे सति सम्पूर्णः चन्द्रमाः यस्यां तिथौ दृश्यते यस्यां पूर्णिमायां दृश्यते तस्याः पूर्णिमायाः राका इति नाम यदा तु अमावास्यायां चन्द्रस्य काचन कला कश्चन अंशः तादृशस्य अंशस्य स्पर्शः भवति तदानीं सा सिनीवाली इति कथ्यते यदा तु पूर्णतया शतांशेषु शतांशाः अपि न भवन्ति तत्र पूर्णतया चन्द्रस्य स्पर्शः नास्ति तादृशी अमावास्या कुहूः इति कथ्यते